संस्कृत वाङ्मये कृषि विज्ञानम् कृषिः मानवीयानाम् आवश्यकतानां पूर्तये मनुष्यस्य महत्तरम् अन्वेषणं वर्तते। कार्यमिदम् आत्मनिर्भर जनसमुदायस्य सूचकम् अस्ति। श्रमसाध्यं कार्यमिदं समस्तवर्णानाम् अनुसरणीयम् आवश्यकं च स्वीकृतम् अस्ति। संस्कृतवाङ्मयस्य अध्ययनेन ज्ञायते यत् धर्मशास्त्रं कृषिं यज्ञं मन्यते, अर्थशास्त्रं वृत्तिरूपेण कृषेः व्याख्यां करोति, कामशास्त्रं कृषेः गणनां चतुष्षष्टिकलासु करोति, मोक्षस्य मूलं बन्धनमिति स्वीकुर्वाणाः तत्त्वदर्शिनः ब्रह्मविद्योपदेशकाः कृषिं चीतिरूपेण कल्पयित्वा सृष्टेः हेतुं मन्यन्ते। भारतीया संस्कृतिः कृषिसंस्कृतिः वर्तते। अस्य विचारस्य प्रतिबिम्बं कृषेः सूक्ते दृश्यते। कृषिद्वारा मानवस्य कल्याणं भवति। प्राणानां संरक्षणं धान्यद्वारा भवति। तस्य धान्यस्य निर्मितिः कृषिद्वारा एव भवति। कृषेः कृते ऋतूनाम् अनुकूलता आवश्यकी। पर्जन्यसूक्ते वर्षाकालस्य यथार्थं वर्णनम् अस्ति। अयं पर्जन्यः भुवि गर्भं स्थापयति। जीवनस्य यावत् महत्त्वम् अस्ति तावदेव कृषेः महत्त्वम् अस्ति। कृषेः धान्यस्य उत्पत्तिः भवति, तस्यान्नस्य भक्षणेन जीवनं स्थिरं भवति। एतत् अस्माकं जीवने कृषेः महत्त्वं प्रतिपादयति। भूमिः सर्वेषां माता अस्ति। तस्याः मातुः उपासनायां नाम एव कृषिः इत्युच्यते। कृषकः आवर्षं स्वमातृभूमेः सेवां कुर्वन् समयं यापयति। अतः सेवायाः प्रसन्ना माता तस्मै विविधप्रकारस्य इप्सितस्य अन्नस्य पेयस्य च आशीर्वादान् प्रयच्छति। एषः मातुः पुत्रस्य च सम्बन्धः वेदेषु प्रसिद्धः वर्तते। माता भूमिः, पुत्रोऽहं पृथिव्याः। भूमिः मम माता अस्ति, अहं च तस्याः पुत्रः अस्मि। एषः भावः वेदे स्पष्टः वर्तते। मनुष्यः असंख्यकान् व्यवसायान् करोति, परन्तु कृषिकार्यम् एषः एकाकी व्यवसायः मनुष्याय उत्तमः वर्तते। यतः अनेन व्यवसायेन एव खाद्यान्नस्य पेयस्य च उत्पत्तिः भवति। वस्त्रनिर्माणस्य मूलसाधनं कार्पासः अपि एतस्याः कृषेः फलरूपः वर्तते। तात्पर्यम् अस्ति यत् अन्नं वस्त्रं च कृषेः उत्पत्तिः वर्तते इति। जीवनाय तु अत्यधिकं महत्त्वपूर्णम् अन्नम् एव भवति यत् कृषेः प्राप्यते। अपरं च लोकलज्जानिवारणाय वस्त्रम् आवश्यकं भवति, तदपि भूमेः एव प्रदानम् अस्ति। आयुष्य प्रदायिन्यः औषधयः, प्रसाधनसंभरणानि, पशूनाम् आहारादिकं च सर्वमेवं कृषिसाध्यम्। कृषिः समाजस्य सार्वकालिकी आवश्यकता वर्तते। कृषिकर्मणो दिव्यत्वं तस्य लोकप्रियतायाः संवर्धनायैव। भारतस्य कृषिविज्ञानं विश्वे प्रख्यातं नितान्तपुरातनं च वर्तते। कृषिविषयकग्रन्थानां पठनात् प्रमाणानि प्राप्यन्ते। कृषिविज्ञानस्य सिद्धान्तानाम् उपादेयता अधुनापि तादृशी एव यादृशी सहस्रवर्षेभ्यः पूर्वमासीत्। महर्षि पराशरः एकः कृषिवैज्ञानिक आसीत्, येन कृषेः सूक्ष्मरहस्यानां वर्णनं स्वग्रन्थेषु सरलतया निबन्धितम्। यथा आचार्य चाणक्येन स्वकीये अर्थशास्त्रे कृषेः उत्पादाः तथा पशुधन प्रबन्धनस्य ये नियमाः कथिताः ते कृषकाणाम् उपयोगाय प्रभवन्ति। वैदिककालादारभ्य ऋषिभिः कृषिसफलतायै मन्त्रैः कामना कृता तद्विषयक सूक्तानि ग्रथितानि। ऋषिभिः दृष्टं यत् हलेन कृष्टां भूमिम् इन्द्रदेवः उत्तमवर्षया सिञ्चेत्, एवं सूर्यनारायणः रश्मिभिः रक्षेत्। उक्तं वेदे यथा शिरा युञ्जन्ति कवयो युगावीतन्वते पृथक् धीरा देवेषु सुम्नयौ। अस्यामुक्तौ निगदितं यत् आस्थावान् बुद्धिमान् जनः विशेषवृक्षप्राप्तये भूमिं हलेन कर्षयित्वा कृषिकार्यं करोति। युनक्तशिरा वितनोत कृते योनौ वपतेह बीजं विराजः स्नुष्टिः सभरा असन् नो नेदीय इत्यसृण्यः पक्वमायवन्। अत्र निर्दिष्टं यत् सर्वप्रथमं हलेन सह भूमिं कर्षयेत्। सम्यक् भूमिं सज्जीकृत्य बीजानि वपेत्। तेन अन्नं विपुलं निष्पद्यते। क्षेत्रात् पक्वान्नं फलितं च प्राप्नुमः। कृष्यभूमेः प्रथमः संस्कारः कर्षणं भवति।
कर्षणं वस्तुतः मंथनमेव येन मृदो मृदुत्वं जायते। पृथ्वी प्रसन्ना हृष्टा च भवति। वपनात् पूर्वं बहुवारं कर्षणस्य विधानम् उपदिशन्ति कृषि विज्ञानविदः। आपस्तंभ धर्मसूत्रे सम्यक् कर्षिते क्षेत्रे वनस्पत्यौषधीनां बीजानां फलवृद्धिर्मता। यथौषधी वनस्पतीनां बीजस्य कर्म विशेषे फलवृद्धि भवेत्येवं बीजवपनं कृषि विज्ञानस्य मेरुदण्ड इति वक्तुं शक्यते। बीजं कृषेः प्रकृतिः। काश्यपः कृषेः प्रथमं धनं बीजराशिम् एव अमन्यत। बीजराशिः परश्रेयः, कृषेस्तु प्रथमं धनम्। उत्तम प्रजाति सुपक्वं स्थूलं मांसलं बीजम् उत्तमम्। प्रयत्नपूर्वकं समरूपाणि बीजानि संग्रहणीयानि। एकरूपं तु यद्बीजं फलं फलति निर्भरम्। एकरूपं प्रयत्नेन तस्मात् बीजं समाचरेत्। बीजानां रक्षणं कर्तव्यम्। उत्तम क्षेत्रेभ्यः उत्तम जातेः पक्वानि स्निग्धानि बीजानि संगृह्य तेषां संस्कारः कर्तव्यः। कृषि कार्यं प्रति जनजागृतिः मानवम् आत्मनिर्भरं कर्तुं दिग्दर्शनमिति सृष्टेः प्रथमं सोपानम् अस्ति। मानवस्य जनसमुदायं प्रति उपस्कर्तुं चमत्कर्तुं च श्रेष्ठम् अन्वेषणम् अस्ति। ऋषिभिः कृषि संस्कृतं सम्पोष्य जीवन योग्य नीति निर्देशकानि दत्तानि वर्तन्ते। उपनिषद यथा अन्नं वै ब्रह्म, अन्नमेव मर्त्य प्राणिनां जनानां च जीवनाधारः। सुभाषितम् अपि पृथिव्यानि त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। वैदिक ब्राह्मणारण्यक ग्रन्थाः प्राथमिक स्थितौ कृषिकर्मणः महत्त्वं तस्य आवश्यकता विषये प्रायः कथयन्ति। पाणिनि मुनेः कालं यावत् समाजे त्रिधा कृषायोग्या योग्यभूमेः निर्धारणं प्राप्यते। हलेन कर्षिता भूमिः हल्या शीत्या वा, लवणीया भूमिः उषरा। कृषिविद्यायाः पुराणेषु अर्थचिन्तकशास्त्रेषु वृत्तिस्मृति नीतिविषयकग्रन्थेषु स्वतन्त्रं लेखनं सम्पादनं च जातम्। कौटिल्यार्थशास्त्रे बाहरस्पत्यसूत्रादिषु कृषिज्ञानम् अपरिहार्यम् इति निगदितम् अस्ति। भारते कृषिकर्मणः महत्त्वं प्रतिपाद्य महर्षि पराशरः स्पष्टं निगदति यत् कंठे कर्णे च हस्ते च सुवर्णं विद्यते यदि उपवासस्तथापि स्याद् अन्नभावेन देहिनाम्। अन्नं हि धान्यसञ्जातं धान्यं कृष्या विना न च तस्मात् सर्वं परित्यज्य कृषिं यत्नेन कारयेत्। आचार्येण वराहमिहिरेणापि कृषिवृष्टयोः वैज्ञानिकपक्षे विशिष्टं बलं दत्तम्। कृषिक्षेत्रे गुणवत्ताम् अङ्गीकृत्य विविधाः प्रयोगाः प्रस्तूयन्ते। फलदानां वृक्षाणां शीघ्रविकासार्थं सम्भावितरोगनिवारणार्थम् उदाहरणानां केचिदंशाः यथा मृद्वीभुः सर्ववृक्षाणां हिता तस्यां तिलान्वपेत् पुष्पितांस्तांश्च मृद्वीयात् कर्मतैतत्प्रथम भुवः। कृषिः वृष्ट्यानुरूपा भवति, अतः पराशरः प्रथममेव वृष्टिं पुष्टयति वदति च वृष्टिमूला कृषिः सर्वा वृष्टिमूलं च जीवनं तस्मादादौ प्रयत्नेन वृष्टिज्ञानं समाचरेत्। कृषि पराशरः ग्रन्थे द्वौ खण्डौ स्तः, वृष्टिखण्डः कृषिखण्डश्च। वृष्टिखण्डः खण्डेऽस्मिन् वृष्टेः विज्ञानं प्रतिपादितं। तत्र राजानयनं, मेघानयनं, पौष्यवृष्टिज्ञानं, माघवृष्टिज्ञानादिकं 12 मासानां ग्रहाणां च वृष्टिविज्ञानम् अनावृष्टिलक्षणादिकं प्रतिपादितम्। कृषिखण्डः अस्मिन् खण्डे कृषेः विज्ञानं संग्रहितं। तत्र कृष्यवेक्षणम्, अन्यमुनीनां मतानि, वाहकविधानं, गोपर्वकथनं, गोयात्राप्रवेशौ, गोमयकूटोद्धारः, हलसामग्रीकथनं, हलप्रसारणं, बीजस्थापनविधिः, बीजवपनविधिः, रोपणविधिः, धान्यकट्टनविधिः, भाद्रजलमोक्षणं, धान्यव्याधिखण्डनमन्त्रः, जलरक्षणं, मार्गे मेधिरोपणं, धान्यस्थापनादयः विधीनां विस्तृतवर्णनं प्राप्यते। पराशरः कृषिविज्ञानस्य अपरिमेयमहत्त्वं प्रतिपादयन् कथयति यत् चतुर्षु वेदेषु पारङ्गतोऽपि शास्त्रवादी विप्रोऽपि कृषिं विना अलक्ष्मीवान् भवति। चतुर्वेदान्तको विप्रः शास्त्रवादी विचक्षणः
अलक्ष्म्याग्रस्य तेषोऽपि प्रार्थना लाघवान्वितः। आधुनिक काले पुरातन कृषि विज्ञानस्य ज्ञान विज्ञान प्रयोगाणां च पुनर्जीवनस्य प्रस्थापनस्य च महती अर्हता विद्यते। कृषि विज्ञानस्यापि ऐतिहासिक पक्षे पुराणेषु विचारः कृतो वर्तते। लोके कृषेः कृषि विज्ञानस्य चोद्भवक्रमस्य चिन्तने पृथोः योगदानं विशेषतया उल्लेखनीयम् अस्ति। रामायणं महाभारतं चेतिहासकाव्ये मन्येते। उभयोरपि ग्रन्थयोः प्रासङ्गिकरूपेण कृषिविज्ञानविषयकतत्त्वानां विवेचनं प्राप्यते। रामायणे अष्टवर्गे कृषिवृद्धिः त्रिवर्गे च वार्ता महत्वपूर्णा उक्ता। महाभारते गृहस्थस्य कृते नैतिक कृषिकर्म आवश्यकं मतं। कौटिल्यकृते अर्थशास्त्रे कृषिप्रबन्धनस्य चर्चा प्राप्यते। सारङ्गधर विरचितः सारङ्गधर पद्धतिः मूलतः आयुर्वेदग्रन्थो वर्तते, किन्तु उपवन विनोद इति नामके अध्याये स कृषितत्त्वानां विस्तृतविवेचनं कृतवान्। भारतस्य वैदिक प्राचीन कृषि परंपरायां ग्रामेषु वनेषु उपवनेषु कृषिक्षेत्रेषु जनाः प्रयोगाणां पद्धतीनां संरक्षणं संवर्धनं च कुर्वन्तः सन्ति। कृषिग्रन्थानां प्रामाण्येन प्रबुद्धजनानां मार्गदर्शनेन कृषेः पशुपालनस्य च ज्ञानविज्ञानं पुनः प्रस्थापनार्थं गाम्भीर्यपूर्णाः प्रयासाः कर्तव्याः। अन्यविज्ञानानां सहैव कृषिविज्ञानस्य लोकप्रियता तस्य क्रियान्वयन सकृत विधेयमेव इत्यस्माकम् उत्तरदायित्वम्। कृषिः धन्यतां पवित्रतां च ददाति। कृषिरेव प्राणिनां जीवनम् अस्ति। कृषकः हिंसादिदोषेभ्यः युक्तोऽप्य अतिथीनां पूजनात् दोषमुक्तो भवति। येन जनेन अतिथिपूजनं कृतं तेन समग्रस्य विश्वस्य पूजनं कृतम् एवं समस्तदेवानाम् अपि पूजनम् आचरितं सः पुरुषोत्तमः स्वयम्। अतः कृषिकर्मणा ईश्वर प्राप्तिः चरम लक्ष्य प्राप्तिः इति शम्।